श्रीमान् वेङ्कटनाथार्य रविकार्तिककेसरी वेदान्ताचार्यवर्यो सन्निधत्तं सदा हृदि अहं मद्रक्षणभरो मद्रक्षणफलं तथाय न मम श्रीपतेरेवेति आत्मानं निक्षिपेद्बुधः न्यस्यां यकिञ्चन श्रीमन्ननुकूलोऽन्यवर्जितय विश्वासप्रार्थनापूर्वम् आत्मरक्षाभरं त्वयि स्वामी स्वशेषं स्ववशं स्वभरत्वेन निर्भरम् वदत्तस्वधिया स्वार्थम् स्वस्मिन्यस्यति मां स्वयम् श्रीमन्नभीष्टवरद स्वामस्मि शरणं गतः एतद्देहावसाने मां भक्त्वादं प्रापय स्वयम् स्वच्छेषत्वे स्थिरधियम् त्वत्प्राप्त्येकप्रयोजनम् निषिद्धकाम्यरहितम् कुरु माम् नित्यचिन्तनम् देवीभूषणहेत्यादिजुष्टस्य भगवं तव नित्यम् निरपराधेषु कैङ्कर्येषु नियुङ्क्ष्वमायाम् माम् मदीयम् च निखिलम् चेतनाचेतनात्मकम् वकैङ्कर्योपकरणम् वरद स्वीकुरु स्वयम् त्वदे सदस्यस्य मम वमेव करुणाकर न प्रवर्तय पापानि प्रवृत्तानि निवर्तय अकृत्यानां च करणम् कृत्यानां वर्जनम् च मे क्षमस्व निखिलम् देवय प्रणतार्तिहर प्रभो श्रीमान्नियत पञ्चाङ्गम् मद्रक्षणभरार्पणम् अजीतरत्वयम् स्वस्मिन्नतोगमिद निर्भरः संसारावर्तवेग प्रशमन शुभदृग्देशिक प्रेक्षितोऽहम् सन्त्यक्तोऽन्यैरुपायैरनुचित चरितेष्वद्य शान्ताभिसन्धिः निश्चन्तस्तत्त्वदृष्ट्या निरवधिकतयम् प्राप्य संरक्षकम् त्वाम् न्यस्य त्वत्पादपद्मे वरद निजभरम् निर्भरो निर्भयोऽस्मि कवितार्जितसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि वेदान्तदेशिकम् वेङ्कटनाथं सद्गुरुवर्यं वन्दे सततम् वेदान्तदेशिकम् वेङ्कटनाथं सद्गुरुवर्यं वन्दे सततम् Thank you.
Thank you.